येनाक्षरमाम्नाय मधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनीय नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनीं सूत्रकारं च प्रणतोऽस्मिन्नित्रयम्। ॐ नमः पाणिनीकात्यायन पतञ्जलिभ्यः शब्दविद्यासम्प्रदायकर्तृभ्यः नमो शिभ्यो नमः सर्वेभ्यः। अद्य शब्दसाधुत्वविचारं पश्यामः। आङ्पूर्वकः हवेयि धातुः तस्य आह्वयते इति योग्यं रूपं वा आह्वयति इति योग्यं वा उभयोः योग्यत्वम् अस्ति वा इति विचारः। प्रसङ्गं दृष्ट्वा एव विवक्षां दृष्ट्वा वाक्यं दृष्ट्वा वयं वक्तुं शक्नुमः आह्वयते इति योग्यं वा आह्वयति इति योग्यं वा। यतोहि उभयधापि प्रयोगाः दृश्यन्ते। मल्लः मल्लम् आह्वयते, गुरुम् आह्वयति, एवम् आह्वयति प्रयोगः अपि दृश्यते लोके, आह्वयते इत्यपि प्रयोगः दृश्यते। उभयोः साधुत्वम् अस्ति वा, विशेषः कश्चन वर्तते वा, अथवा कस्यचिद् एकस्यैव साधुत्वम् इति विचारः सम्प्रति क्रियते। तत्र एकं वाक्यं दृष्ट्वा तत्र किं योग्यमिति विचार्य अनन्तरम् उभयोः योग्यायोग्यविचारं कुरु। गुरुम् आह्वयते इति किञ्चित् वाक्यम्। अस्मिन् वाक्ये आह्वयते इति वयं पश्यामः आत्मनेपदित्वेन आङ्पूर्वक ह्वेय् धातोः प्रयोगः दृश्यते। किमयं योग्यः इति चेत् यः प्रसङ्गः अस्ति अत्र, अस्मिन् प्रसङ्गे एषः परस्मैपदित्वेन प्रयोक्तव्यः, आह्वयति इति भवेत्, परन्तु आह्वयते इति प्रयुक्तं तत् अयोग्यम्। किमर्थम्? ह्वेय् इति कश्चन धातुः, एषः उभयपदि धातुः। कर्तुगामिक्रियाफले अर्थात् क्रियायाः फलं कर्तारम् अनुसृत्य भवति, तर्हि तत्र आत्मनेपदत्वं, तथा नास्ति चेत् परस्मैपदत्वं भवति एतस्य ह्वेय् इति धातोः विषये। सर्वत्र इति न, एतस्य धातोः विषये। तादृशाः केचन धातवः सन्ति यत्र कर्तृगामिनि क्रियाफले आत्मनेपदित्वम् एवं तद्भिन्ने परस्मैपदित्वम् इति, अतः उभयपदि धातुः इति व्यवहरन्ति। उदाहरणार्थं परस्मैपदं लट् लकारश्चेत् तस्य रूपाणि ह्वयति ह्वयतः ह्वयन्ति। आत्मनेपदं चेत् लट् लकारे ह्वयते ह्वयेते ह्वयन्ते इत्येवं प्रकारेण रूपाणि भवन्ति। गुरुम् आह्वयते इत्यत्र आह्वयति इत्येव किमर्थं योग्यम्, आह्वयते इति किमर्थम् अयोग्यम् इति चेत् तत्र एकः नियमः अस्ति। आङ्पूर्वकः यः ह्वेय् इति धातुः तस्य स्पर्धायाम् अर्थे आत्मनेपदित्वं भवति। केन? स्पर्धायाम् आङ्गः इति सूत्रे। स्पर्धा इति अर्थः विवक्षितः, तर्हि तत्र आङ्पूर्वकः यः ह्वेय् धातुः तस्य आत्मनेपदत्वेन प्रयोगः भवेत्, तर्हि आह्वयते इति तदा भवति। स्पर्धार्थः नास्ति, तर्हि तु परस्मैपदित्वमेव, अतः आह्वयति, एवं गुरुम् आह्वयति इति अस्मिन् सन्दर्भे योग्यं भवति। स्पर्धायां तु आह्वयते इत्यपि योग्यं, यथा मल्लः मल्लम् आह्वयते, छात्रः छात्रम् आह्वयते, तत्र स्पर्धा अस्ति। एवं प्रसङ्गं दृष्ट्वा तादृशः स्पर्धार्थः विवक्षितश्चेत् आह्वयते इति, तथा नास्ति चेत् केवलम् आह्वानं, तर्हि आह्वयति इति योग्यः भवति। सभासु वयं पश्यामः आह्वये इति वदन्ति, एतं पण्डितम् अहं सभायाम् आह्वये इति वदन्ति, परन्तु तत्र आह्वयामि इति प्रयोगेन योग्यत्वं भजते। एवम् एषः विचारः अत्र समाप्तः। नमस्काराः।